श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 81तमः सर्गः। विज्ञाय तु मनस्तस्य राघवस्य महात्मनः सन्निवृत्याहवात् तस्मात् संविवेश पुरं ततः। सोऽनुस्मृत्य वधं तेषां राक्षसानां तरस्विनां क्रोधतां रेक्षणः शूरः निर्जगाम महाद्युतिः। स पश्चिमेन द्वारेण निर्ययौ राक्षसैर्वृतः इन्द्रजित्तु महावीर्यः पौलस्त्यो देवकण्टकः। इन्द्रजित्तु ततो दृष्ट्वा भ्रातरौ रामलक्ष्मणौ रणायाभ्युद्यतौ वीरौ मायां प्रादुष्करोत्तदा। इन्द्रजित्तु रथे स्थाप्य सीतां मायामयीं ततः बलेन महतावृत्य तस्यावधमरोचयत्। मोहनार्थं तु सर्वेषां बुद्धिं कृत्वा सुदुर्मतिः हन्तुं सीतां व्यवसितः वानराभिमुखो ययौ। तं दृष्ट्वा त्वभिनिर्यान्तं नगर्याः काननौकसः उत्पेतुरभिसङ्क्रुद्धाः शिलाहस्तायुयुत्सवः। हनूमान् पुरतस्तेषां जगाम कपिकुञ्जरः प्रगृह्य सुमहत्शृङ्गं पर्वतस्य दुरासदम्। स ददर्श हतानन्दां सीताम् इन्द्रजितो रथे एकवेणीधरां दीनाम् उपवासकृशाननाम्। परिक्लिष्टैकवसनाम् अमृजां राघवप्रियां रजोमलाभ्याम् आलिप्तैः सर्वगात्रैर्वरस्त्रियम्। तां निरीक्ष्य मुहूर्तं तु मैथिलीत्यध्यवस्यतो बभूवाचिरदृष्टा हि तेन सा जनकात्मजा। तां दीनां मलदिग्धाङ्गीं रथस्थां दृश्यमैथिलीं बाष्पपर्याकुलमुखः हनुमान् व्यथितोऽभवत्। अब्रवीत् तां तु शोकार्तां निरानन्दां तपस्विनीं सीतां रथस्थितां दृष्ट्वा राक्षसेन्द्रसुताश्रिताम्। किं समर्थितमस्येति चिन्तयन् स महाकपिः सहतैर्वानरश्रेष्ठैः अभ्यधावत रावणिम्। तद्वानरबलं दृष्ट्वा रावणिः क्रोधमूर्च्छितः कृत्वा विकोशं निस्त्रिंशं मूर्ध्नि सीतां परामृशत्। तां स्त्रियं पश्यतां तेषां ताडयामास रावणिः क्रोशन्तीं राम रामेति मायया योजितां रथे। गृहीतमूर्धजां दृष्ट्वा हनूमान् दैन्यमागतः शोकजं वारिनेत्राभ्याम् असृजन्मारुतात्मजः। तां दृष्ट्वा चारु सर्वाङ्गीं
रामस्य महिषीं प्रियाम् अब्रवीत् परुषं वाक्यं क्रोधाद्रक्षोऽधिपात्मजम् दुरात्मन् आत्मनाशाय केशपक्षे परामृशः ब्रह्मर्षीणां कुले जातः राक्षसीं योनिमाश्रितः धिक् त्वां पापसमाचारं यस्य ते मतिरीदृशी नृशंसानार्य दुर्वृत्त क्षुद्र पापपराक्रमा अनार्यस्येदृशं कर्म घृणा ते नास्ति निर्घृणा च्युता गृहाच्च राज्याच्च रामहस्ताच्च मैथिली किं तवैषापराधा हि यदेनां हन्तुमिच्छसि सीतां च हत्वा न चिरं जीविष्यसि कथञ्चन वतार्हकर्मणानेन मम हस्तगतो ह्यसि ये च स्त्रीघातिनां लोकाः लोकवध्येषु कुत्सिताः इह जीवितमुत्सृज्य प्रेत्य तान् प्रतिपत्स्यसे इति ब्रुवाणो हनुमान् सायुधैर्हरिभिर्वृतः अभ्यधावत संक्रुद्धः राक्षसेन्द्रसुतं प्रति आपतन्तं महावीर्यं तदनीकं वनौकसां रक्षसां भीमवेगानाम् अनीकं तु न्यवारयत् सतां बाणसहस्रेण विक्षोभ्य हरिवाहिनीं हरिश्रेष्ठं हनुमन्तम् इन्द्रजित् प्रत्युवाचः सुग्रीवस्त्वञ्च रामश्च यन्निमित्तम् इहागताः तां हनिष्यामि वैदेहीम् अद्यैव तव पश्यतः इमां हत्वा ततो रामं लक्ष्मणं त्वां च वानर सुग्रीवं च वधिष्यामि तं चानार्यं विभीषणम् न हन्तव्याः स्त्रियश्चेति यद्ब्रवीषि प्लवङ्गमा पीडाकरम् अमित्राणां यत् स्यात् कर्तव्यमेव तत् तमेव मुक्त्वा रुदतीं सीतां मायामयीं तदा सितधारेण खड्गेन निजघानेन्द्रजित् स्वयम् यज्ञोपवीतमार्गेण भिन्ना तेन तपस्विनी सा पृथिव्यां पृथुश्रोणी पपात प्रियदर्शना तामिन्द्रजित् स्वयं हत्वा हनूमन्तम् उवाचः मया रामस्य पश्येमां कोपेन च निषूदिताम् एषा विशस्ता वैदेही विफलो वः परिश्रमः ततः खड्गेन महता हत्वा ताम् इन्द्रजित् स्वयं हृष्टः स रथमास्थाय विननाद महास्वनम् वानराः शुश्रुवुः शब्दम् अदूरे प्रत्यवस्थिताः व्यादितास्यस्य नदतः तद्दुर्गं संश्रितस्य च तथा तु सीतां विनिहत्य दुर्मतिः प्रहृष्टचेताः स बभूव रावणिः
तं हृष्टरूपं समुदीक्ष्य वानराः विषण्णरूपाः सहसा प्रदुद्रुवुः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 81तमः सर्गः।